इतः परं मिथ्यात्वनिरूपणे प्रथमलक्षणे सिद्धान्तपक्षः आरभ्यते। तत्र सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपं धर्मद्वयम् इति विवक्षायां व्याघातः अर्थान्तरं साध्यवैकल्यम् इति त्रयः दोषाः उक्ताः आसन्। ते त्रयः अपि दोषाः न सन्ति इति इतः परम् उच्यते। तत्र व्याहतिः इति यः प्रथमः दोषः उक्तः सः एवं रूपेण एवं विकल्पेन व्याहतिः इति दोषः आक्षिप्तः स्याद्वा इति विकल्प्यदूषणम् एव क्रियते। व्याहतिः इति दोषः नास्ति इति विकल्प्य एव दूष्यते। तत्र त्रयः विकल्पाः वर्तन्ते। प्रथमः विकल्पः वर्तते सत्त्वासत्त्वयोः परस्परविरहरूपतया तदत्यन्ताभावयोः असामानाधिकरण्यं वा इति प्रथमः विकल्पः। द्वितीयः सत्त्वासत्त्वयोः परस्परविरहव्यापकतया तदत्यन्ताभावयोः असामानाधिकरण्यं वा। तृतीयः सत्त्वासत्त्वयोः परस्परविरहव्याप्यतया तदत्यन्ताभावयोः असामानाधिकरण्यं वा इति तृतीयः विकल्पः वर्तते। एवं एकैकेन विकल्पेन अपि अथवा एकैकेन पक्षेण अपि तत्र व्याहतिः साधयितुं नैव शक्यते इति इदानीं सिद्धान्ती वदति। तत्र यः प्रथमः विकल्पः सत्त्वासत्त्वयोः परस्परविरहरूपतया तदत्यन्ताभावयोः असामानाधिकरण्यमिति, सः विकल्पः न भवितुमर्हति। यतः तेन आक्षेपकाले एवं व्याहतिः आक्षिप्ता आसीत्। सत्त्वात्यन्ताभावो नाम असत्त्वम्, असत्त्वात्यन्ताभावो नाम सत्त्वम्। अर्थात् सत्त्वं नाम अबाध्यत्वम्, असत्त्वं नाम बाध्यत्वम् इति सत्त्वासत्त्वयोः निर्वचनपुरस्सरं तेन परस्परविरहरूपतया व्याहतिः आक्षिप्ता आसीत्। परन्तु इदानीं सत्त्वासत्त्वयोः अबाध्यत्वबाध्यत्वरूपनिर्वचनं नास्ति। परन्तु सत्त्वासत्त्वयोः अधुना अबाध्यत्वबाध्यत्वरूपनिर्वचनं न क्रियते। परन्तु सत्त्वं नाम त्रिकाल अबाध्यत्वम् इति, असत्त्वं नाम क्वचिदप्युपाधौ सत्त्वेन प्रतीयमानत्व अनधिकरणत्वम् इति। एवं यदि सत्त्वासत्त्वयोः निर्वचनं क्रियते तर्हि परस्परविरहरूपतया सत्त्वासत्त्वयोः तदत्यन्ताभावयोः असामानाधिकरण्यं नैव वक्तुं शक्यते। यतः सत्त्वात्यन्ताभावो नाम असत्त्वम् अर्थात् बाध्यत्वम् इति अर्थः नैव आयाति। एवं सत्त्वासत्त्वयोः निर्वचने कृते प्रथमतया लक्षणसमन्वयः कथं भवति इति पश्यामः। घटे अधुना लक्षणसमन्वयं पश्यामः। घटः वर्तते, तत्र घटे सत्त्वात्यन्ताभावो नाम असत्त्वम् इति अर्थः नैव स्वीक्रियते। सत्त्वात्यन्ताभावो नाम त्रिकाल अबाध्यत्वाभावः घटे वर्तते। त्रिकाल अबाध्यत्वाभावः वर्तते, अर्थात् प्रकृते व्यावहारिककाले अबाध्यत्वम् अस्ति चेदपि ब्रह्मज्ञाने तु घटः बाध्यते इति कृत्वा त्रिकाल अबाध्यत्वं नास्ति। तस्मात् त्रिकाल अबाध्यत्वाभावः वर्तते, अर्थात् सत्त्वात्यन्ताभावः वर्तते। असत्त्वं नाम सत्त्वेन प्रतीत्यनर्हत्वम् इत्यर्थः। क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् इत्यर्थः। तदपि नास्ति, यतोहि क्वचिदुपाधौ सत्त्वेन प्रतीयते घटः। तस्मात् कारणात् असत्त्वम् अपि नास्ति, सत्त्वम् अपि नास्ति। अतः सत्त्वाभावः वर्तते, सत्त्वात्यन्ताभावः वर्तते, असत्त्वात्यन्ताभावश्च घटे वर्तते इति कृत्वा सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयसत्वात् घटः मिथ्या इति लक्षणसमन्वयः। एवं सत्त्वासत्त्वनिर्वचने कृते तृतीयः यः दोषः प्रदर्शितः साध्यवैकल्यमिति, सोऽपि दोषः नास्ति। तृतीयः दोषः कः अस्ति इत्युक्ते साध्यवैकल्यं
दृष्टान्ते साध्याभावः इति। दृष्टान्तः वर्तते शुक्तिरूप्यं। शुक्तिरूप्ये सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयं वर्तते। अर्थात् त्रिकालाबाध्यत्वं तु नास्ति, अतः सत्त्वात्यन्ताभावः वर्तते। असत्त्वं नाम क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वं तत्तु नास्ति। प्रतीयमानकाले तस्य सत्त्वं वक्तव्यमेव इति अर्थापत्तिप्रमाणेन वयं शुक्तिरूप्यस्यापि सत्त्वं प्रतीयमानकाले वदामः। तस्मात् कारणात् क्वचिदप्युपाधौ शुक्तौ सत्त्वेन प्रतीत्यर्हत्वम् एव शुक्तिरूप्ये वर्तते इति कृत्वा असत्त्वमपि नास्ति, अर्थात् असत्त्वात्यन्ताभावः वर्तते। एवं सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयं शुक्तिरूप्ये वर्तते इति कृत्वा न साध्यवैकल्यम् इति तृतीयः दोषः निवारितः। एवं प्रथमः अपि दोषः परस्परविरहरूपतया व्याहतिः यदि उच्यते तदानीं सोऽपि दोषः नास्ति इति निवारणं कृतम्। इतः परं प्रथमे व्याघात इति दोषे द्वितीयः विकल्पः अनन्तरं तृतीयः विकल्पः यः वर्तते तदिदानीं वयं पश्यामः। तत्र व्याघातः इति दोषे एवं रूपेण विकल्पाः दत्ताः। परस्परविरहरूपतया इति प्रथमः विकल्पः, द्वितीयः परस्परविरहव्यापकतया इति। अर्थात् सत्त्वासत्त्वयोः परस्परविरहव्यापकतया तदत्यन्ताभावयोः असामानाधिकरण्यम् इति द्वितीयः विकल्पः अस्ति। एवं द्वितीयपक्षेण तत्र व्याहतिः इति दोषः प्रदर्शयितुं न शक्यते इति इतः परं निरूप्यते। तत्र द्वितीयविकल्पः वर्तते परस्परविरहव्यापकतया सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावयोः असामानाधिकरण्यमिति। एतस्य अर्थः इत्थं भवति, सत्त्वात्यन्ताभावव्यापकम् असत्त्वम्, असत्त्वात्यन्ताभावव्यापकं सत्त्वम् इति। अर्थात् एतस्यापि अर्थः एवं भवति, यत्र यत्र सत्त्वात्यन्ताभावः तत्र तत्र असत्त्वं, यत्र यत्र असत्त्वात्यन्ताभावः तत्र तत्र सत्त्वम् इति। यत्र यत्र सत्त्वात्यन्ताभावः तत्र तत्र असत्त्वम् इत्यस्य कः अर्थः इत्युक्ते, यत्र यत्र स्थले सत्त्वात्यन्ताभावः अस्ति तत्र तत्र असत्त्वं भवेत्, परन्तु सत्त्वासत्त्वयोः सिद्धान्तानुसारेण यद् निर्वचनं कृतं तदनुसारेण इह सत्त्वात्यन्ताभावव्यापकम् असत्त्वं नैव वक्तुं शक्यते। अर्थात् यत्र यत्र सत्त्वात्यन्ताभावः शुक्तिरूप्ये तत्र तत्र असत्त्वं वक्तुमेव न शक्यते, तत्र तत्र असत्त्वमेव नास्ति, शुक्तिरूप्ये असत्त्वमेव नास्ति, असत्त्वात्यन्ताभावः एव वर्तते इति। तस्मात् कारणात् सत्त्वात्यन्ताभावव्यापकम् असत्त्वम् इत्यपि कथयितुं न शक्यते, असत्त्वात्यन्ताभावव्यापकं सत्त्वम् इत्यपि कथयितुं न शक्यते, यतः शुक्तिरूप्ये व्यभिचारात्। तस्मात् कारणात् यः द्वितीयः विकल्पः प्रदर्शितः तेन अथवा तदनुसारेण प्रकृते व्याहतिः इति दोषः प्रदर्शयितुं न शक्यते इति। तृतीयः विकल्पः वर्तते सत्त्वव्याप्य असत्त्वात्यन्ताभावः, असत्त्वव्याप्य सत्त्वात्यन्ताभावः। अर्थात् परस्परविरहव्याप्यतया सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावयोः असामानाधिकरण्यं वा इति यः तृतीयः विकल्पः वर्तते सः इदानीं चिन्त्यमानः अस्ति। तस्य अयमर्थः सत्त्वव्याप्य असत्त्वात्यन्ताभावः, असत्त्वव्याप्य सत्त्वात्यन्ताभावः इति। इदं तु एतादृशविकल्पस्तु व्याहतिं नैव प्रयोजयति, असामानाधिकरण्यं नैव प्रयोजयति इति कृत्वा अयं विकल्पः अपि दूषितः भविष्यति। कथम् इदं परस्परविरहव्याप्यतया तदत्यन्ताभावयोः असामानाधिकरण्यं प्रति कथम् अत्र प्रयोजकत्वं नास्ति इत्येतत् एकेन उदाहरणेन उच्यते।
गोत्व अश्वत्वयोः परस्परविरहव्याप्यत्वेऽपि तदभावयोः उष्ट्रादौ एकत्र सहोपलम्भात्। गोत्वाभावः अश्वत्वाभावः इति द्वयं वर्तते। अनयोः द्वयोः अपि अत्यन्ताभावयोः एकत्र समवधानं दृष्टम् उष्ट्रादौ। तस्मात् कारणात् परस्परविरहव्याप्यतया तदत्यन्ताभावयोः असामानाधिकरण्यम् इति यद् वर्तते तत्र परस्परविरहव्याप्यत्वं तावत् परस्परविरहव्याप्यतया तावत् तदत्यन्ताभावयोः असामानाधिकरण्यं प्रति प्रयोजकत्वमेव नास्ति। तस्मात् तृतीयः अपि विकल्पः दूषितः। तर्हि एतावता केनापि पक्षेण परस्परविरहरूपतया वा परस्परविरहव्यापकतया वा परस्परविरहव्याप्यतया वा कथञ्चिदपि तत्र व्याहतिः असामानाधिकरण्यं दर्शयितुं न शक्यते इति कृत्वा प्रथमः दोषः समाहितः। तृतीयोऽपि दोषः समाहितः एव। साध्यवैकल्यमिति दोषः एतावता समाहितः एव। अधुना द्वितीयः दोषः समाहितः भवेत्। तदर्थम् इतः परं चिन्तनं। द्वितीयः दोषः आसीत् अर्थान्तरमिति। कथमाक्षिप्तमासीत् इत्युक्ते निर्धर्मकस्य ब्रह्मणः सत्त्वम् इत्यपि धर्मो नास्ति असत्त्वमित्यपि धर्मो नास्ति। अतः सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयं वर्तते चेदपि निर्धर्मकस्य ब्रह्मणः सद्रूपत्वात् सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयं यद् मिथ्यात्वप्रयोजकं तदस्ति चेदपि तत्र मिथ्यात्वं नास्ति। एवमेव प्रपञ्चस्यापि सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयं भवतु, प्रपञ्चस्यापि सद्रूपत्वमस्ति इति वयं कथयित्वा प्रपञ्चस्यापि सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयं मिथ्यात्वप्रयोजकं वर्तते चेदपि मिथ्यात्वं न कथयामः इति विवक्षितार्थसिद्धिं विना मिथ्यात्वसिद्धिं विना साध्यस्य पक्षे पर्यवसानरूप अर्थान्तरम् इति दोषः आक्षिप्तः आसीत्। परन्तु अर्थान्तरमिति दोषः अत्र न भवितुमर्हति। यतः सद्रूपत्वमिति यद्वर्तते तत् प्रपञ्चे नास्ति, केवले ब्रह्मणि वर्तते। कुतः भोः कथं वदति भवान् ब्रह्मणि केवलं वर्तते प्रपञ्चे नास्ति सद्रूपत्वमिति इति चेत् एकेनैव सर्वानुगतेन सत्त्वेन सर्वत्र सत्प्रतीतिः उपपादयितुं शक्यते चेत् पुनः प्रपञ्चेपि पुनः सद्रूपत्वं वर्तते इति प्रपञ्चेपि साधने मानाभावात् किञ्चित् प्रमाणं नास्ति। यदि प्रपञ्चेपि पुनः सद्रूपत्वं पृथक्तया अङ्गीक्रियते तर्हि अनुगतव्यवहार अभावोऽपि भवति। अनुगतः व्यवहारः न सेत्स्यति। अर्थात् घटस्सन् पटस्सन् इत्येवं रूपेण सर्वत्रापि अनुस्यूततया यत् सत्त्वं वर्तते तत्सत्त्वं घटस्य न पटस्य न अपि तु ब्रह्मणः एव। एवं रूपः यः अनुगतप्रत्ययः व्यवहारः वर्तते सः न प्रयुज्येत। अतः सद्रूपत्वं ब्रह्मणः एव वर्तते। तस्मात् कारणात् ब्रह्मणः सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयम् अस्ति चेदपि तत्र सद्रूपत्वात् मिथ्यात्वं नास्ति। प्रपञ्चस्य तु सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयम् अस्ति, सद्रूपत्वञ्च नास्ति इति कृत्वा मिथ्यात्वप्रयोजकसत्त्वात् मिथ्यात्वमपि वक्तव्यमेव इति अर्थान्तरमित्यपि दोषः समाहितः। इतः परं कश्चित् जनः प्रपञ्चे अपि कथञ्चित् सद्रूपत्वम् आनयामि इति बहु प्रयासेन सद्रूपत्वम् आनयितुं गच्छति चेदपि तं प्रति वयं वदामः अन्यद् लक्षणं। सत्प्रतियोगिक असत्प्रतियोगिकभेदद्वयं वा साध्यम् इति। सत्प्रतियोगिक असत्प्रतियोगिकभेदद्वयं वा साध्यम् अर्थात् सत्प्रतियोगिकः भेदः
इति एकः भेदः, असत्प्रतियोगिकः भेदः इति द्वितीयः भेदः। एवं सत्प्रतियोगिक असत्प्रतियोगिकभेदद्वयं यत्र वर्तते तदेव हि मिथ्या इति एवं रूपेण लक्षणं क्रियते चेत् तदानीं कथं भविष्यति इति पश्यामः। प्रथमतया लक्षणसमन्वयः। सद्भेदः असद्भेदः। सद्भेदः घटे वर्तते, यतोहि तदेव सद् न। अनन्तरम् असद्भेदोऽपि वर्तते, यतोहि अयम् असत्पदार्थो न। अतः सद्भेद असद्भेदरूपभेदद्वयम् अपि घटे वर्तते इति कृत्वा लक्षणसमन्वयस्तु जातः। इदानीं भेदश्च अत्र आत्यन्तिकः एव भेदः अत्र बोद्धव्यः वर्तते। सदवृत्तिः सद्भेदः, सद् नास्ति चेत् तत्र सद्भेदः अस्ति इत्यर्थः। असद् नास्ति चेत् तत्र असद्वृत्तिः असदवृत्तिः एव असद्भेदः इति। एवम् अयमाशयः वर्तते। सत्त्वधर्मराहित्ये अपि सद्रूपत्वं प्रपञ्चस्य कथञ्चित् वक्तुम् उत्साहेत अपि, परन्तु प्रपञ्चे सत्प्रतियोगिकभेदसिद्धौ प्रपञ्चस्य सद्रूपत्वं वक्तुं न कथमपि शक्यते इति। तर्हि सत्प्रतियोगिकभेदः एव प्रपञ्चे वर्तते चेत् तदानीं सद्रूपत्वं नैव वक्तुं शक्यते। तर्हि इदानीं लक्षणं तु आगतं, सद्रूपत्वं नास्ति, अर्थात् सत्प्रतियोगिकभेदः असत्प्रतियोगिकभेदश्च प्रपञ्चे वर्तते इति एतावता साधितमस्ति। तदुपरि सद्रूपत्वं यदि प्रपञ्चस्य स्यात् तर्हि प्रपञ्चस्य मिथ्यात्वं वारयितुं शक्येत। तदानीं पुनः अपि अर्थान्तरमिति दोषः आक्षिप्येत। परन्तु प्रपञ्चस्य सत्प्रतियोगिक असत्प्रतियोगिकभेदद्वयं वर्तते, परन्तु सद्रूपत्वं कथञ्चिदपि सत्प्रतियोगिकभेदः उच्यते इति कृत्वा कथञ्चिदपि सद्रूपत्वं प्रपञ्चस्य वक्तुं न शक्यते इति कृत्वैव प्रपञ्चस्य मिथ्यात्वं तु सुनिश्चितम्। अर्थात् तत्र अर्थान्तरमिति दोषः नैव आक्षेप्तुं शक्यते इति। एवं रूपेण सत्प्रतियोगिक असत्प्रतियोगिकभेदद्वयं वा साध्यम् इत्येतदपि साधितम्।